श्री गणेशाय नमः। अथ श्री महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगद उत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जयाकूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः। धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपां दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपां समादध्यो देवदेवाय ते नमः। दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा
न रोगावातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान्नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चार्थकार्योरणीव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तुदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं
देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चार्थकार्योरणीव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय
तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परं कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चार्थकार्योरणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिं ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः
धर्म संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्तिनाशाय धृतां नारी जलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभम्। ददामि परमप्रीतः स्तवस्यास प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परं कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा। नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा। न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम्। नाशयामि न सन्देहश्चार्थकार्योरणेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम्। ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः। देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारे कामजनका सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा। मत्स्यावतारे वेदानाम् उद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे सूर्यकार्यसमर्पका। अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय
त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परं कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चार्थकार्योरणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिं ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका
सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जयाकूपारदैत्यारी सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिं योषान् उञ्जहार महाविभुः। धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः। य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चार्थकार्योरणेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिं। ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं
विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपां दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपां समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्
गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चार्थकार्योरणीव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तुदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः
य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान्नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चार्थकार्योरणीव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षां ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनका सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जया कूपारदैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजेर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं चञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भ्राराक्रान्तां महिम्योषान् उञ्जहार महाविभुः धर्मसंस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतां नारी जलात्मसु रूपं येन त्वया देव
कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः य एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परं कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्राम्येतत् गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चार्थकार्योरणेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशा कपिम्।